नमस्ते सर्वेषां स्वागतम्। सुभाषितं संस्कृतम् इति वर्गं प्रति सर्वेषां स्वागतम्। आरम्भे वयं प्रार्थनां वदामः। प्रार्थनया आरम्भं कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वयं गतदिनेषु सुभाषितानि पठितवन्तः। तेषां सुभाषितानां प्रतिदिनं स्मरणं भवन्तः कुर्वन्ति। सुभाषितस्य स्मरणेन सह तत्रत्य विषयमपि स्मरामः, एवम् अग्रे अग्रे गच्छामः। अद्य गतदिने प्रेषितं भाषितं पश्यामः, अग्रे गच्छामः। एतद् सुभाषितं वस्तुतया एकः सरलः श्लोकः अस्ति। जम्बूफलानि पक्वानि पतन्ति विमले जले। जम्बूफलानि पक्वानि पतन्ति विमले जले। कपि कंपित शाखायाः गुळु गुग्गुळु गुग्गुळु। एकवारं यथा श्लोकं पठामः तथा एकवारं पठामि, सर्वेपि अनुवदन्तु। जम्बूफलानि पक्वानि, जम्बूफलानि पक्वानि पतन्ति विमले जले, पतन्ति विमले जले। कपि कंपित शाखाया, कपि कंपित शाखाया गुळु गुग्गुळु गुग्गुळु, गुळु गुग्गुळु गुग्गुळु। एतत् वस्तुतया गुळु गुग्गुळु गुग्गुळु इति एकः शब्दः। एषः श्लोकः अपि महाकविकालिदासः रचितवान्। एतं श्लोकं महाकविकालिदासः एव रचितवान् इति कथा। तत्र एवमस्ति, जम्बूफलानि पक्वानि। एकः जम्बूवृक्षः अस्ति, जम्बूवृक्षस्य उपरि पक्वानि फलानि सन्ति।
तानि फलानि यदा कपिः वानरः कंपनं करोति शेकिंग करोति तदा विमले जले पतन्ति फलानि पतन्ति तदा कः शब्दः भवति गुळु गुग्गुळु गुग्गुळु एवं शब्दः यः भवति तस्य शब्दस्य परिचयं कृत्वा कविः एतं श्लोकं रचितवान् अत्र जम्बूफलानि पक्वानि पतन्ति विमले जले कपिकम्पितशाखायाः गुळु गुग्गुळु गुग्गुळु इति शब्दाः सन्ति जम्बूफलानि वयं तु पूर्वं पठितवन्तः फलं फले फलानि अकारान्त नपुंसकलिङ्गशब्दः अस्ति इति तस्य एकवचनं जम्बूफलम् इति अस्ति द्विवचनं जम्बूफले इति अस्ति बहुवचनमस्ति जम्बूफलानि इति तदा जम्बूफलानि पक्वानि पक्वानि इत्युक्ते तत् अत्यन्त मधुराणि जातानि यथा खादितुम् अत्यन्तं मधुरयुक्तं अभवत् तदा पक्वानि फलानि कच्चा नास्ति पक्का अभवत् तानि फलानि यदा जले पतन्ति फलानि पतन्ति जम्बूफलं पतति जम्बूफले फलद्वयं भवति चेत् पततः जम्बूफलानि पतन्ति यदा बहुवचनं भवति क्रियापदस्यापि बहुवचनं भवति वयं सम्भाषणवर्गसमये अपि पठितवन्तः पतति पतन्ति जम्बूफलं पतति जम्बूफले पततः जम्बूफलानि पतन्ति इदानीं वदति इति क्रियापदं स्वीकरोतु एकवारं पश्यामः बालकः वदति बालकौ वदतः बालकाः वदन्ति बालिका गच्छति बालिके गच्छतः बालिकाः गच्छन्ति छात्रः पठति छात्रे पठतः छात्राः पठन्ति जननी पचति जनन्यौ पचतः जनन्यः पचन्ति मेघः गर्जति मेघौ गर्जतः जम्बूफलानि पक्वानि इति सुभाषितं दृष्टवन्तः तत्र जम्बूफलानि इति सन्ति पतन्ति इति अपि अस्ति जम्बूफलानि पतन्ति वस्तुतया अद्य पर्यन्तं गत चत्वारः वर्गाः क्लासेस् यद् समाप्तं तत्र एते विषयाः आसन् एतत् सर्वं वयं पठितवन्तः तत्र प्रथमम् आगच्छति शब्दाः वयं चिन्तितवन्तः द्विविधाः शब्दाः मुख्यतया सन्ति प्रथमं नाम शब्दाः अथवा नामपदानि द्वयमपि समान अर्थे उपयोगः अस्ति पदम् अथवा शब्दः द्वितीयं क्रियापदम् नामस्य नाम्नः एवं भवति लिङ्गत्रयं भवति पुल्लिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गं वयं तद् जानीमः बालकः इत्युक्ते पुल्लिङ्गं बालिका अथवा नदी सोदरी जननी एतत् सर्वं स्त्रीलिङ्गशब्दाः पुस्तकं वाहनं मुखं नगरम् एतत् सर्वं नपुंसकलिङ्गशब्दाः
अत्र त्रिविधं ये शब्दाः सन्ति तेषां शब्दानां वचनत्रयमपि अस्ति. एकवचनं वयं जानीमः, बालकः, पत्रिका, नदी अथवा लेखनी, पुस्तकम्, एतत् सर्वम् एकवचनमस्ति. यथा एतत् सर्वं द्वयं भवति तथा द्विवचनं भवति. लेखनी लेखन्यौ, लेखनी लेखन्यौ इति भवति. एवं प्रकारेण द्विवचनं तत्र द्वयं भवति. बालकः बालकौ, लेखनी लेखन्यौ, पत्रिका पत्रिके. बहुवचनं वयं पूर्वं पठितवन्तः, बालकाः बालकः बालकाः, ग्रामः ग्रामाः, देशः देशाः, हस्तः हस्ताः, पुरुषः पुरुषाः, जनकः जनकाः. एवम् एकवचनं बहुवचनं परिचितमस्ति. स्त्रीलिङ्गे अपि अस्ति, पत्रिका पत्रिके, तद् नूतनमस्ति. पत्रिकाः बहुवचनं समानमस्ति. पत्रिका पत्रिकाः, मापिका स्केल् मापिकाः, पेटिका पेटिकाः, नासिका नासिकाः. एवं प्रकारेण आ आह एकवचनं बहुवचनं स्त्रीलिङ्गे एकम्. लेखनी लेखन्यः बहुवचनं भवति, लेखन्यः. अङ्कुली अङ्कुल्यः अङ्कुल्यः. कूपी कूप्यः. नदी नद्यः. सोदरी सोदर्यः. जननी जनन्यः. वयं जानीमः. एवं पुस्तकं पुस्तकं पुस्तकानि पुस्तकानि पुस्तकं पुस्तकानि वयं जानीमः. एवं बहुवचनं पुस्तकानि इति सन्ति. एवं लिङ्गं वचनम् अस्माकं परिचितम् अस्ति. अत्र एकः अंशः नूतनः अस्ति, अन्तः इति वयम् उक्तवन्तः. यदा बालकः बालकः इति अकारान्तः इति उक्तवन्तः, अकारान्तपुल्लिङ्गशब्दः. सामान्यम् अह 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 इति यद् भवति तद् सर्वं सामान्यतया पुल्लिङ्गशब्दाः भवन्ति. बालकः, देशः, ग्रामः, आसन्तः, पुरुषः, एवम् एते सर्वे शब्दाः पुल्लिङ्गशब्दाः. अत्र अन्ते पश्यतु, बालकः. पूर्वं वयं चार्ट् दृष्टवन्तः, अग्रे पुनः अस्पष्टमस्ति, श्वः अपि दर्शयामि. केचन प्रश्नं पृष्टवन्तः, अतः वदामि. तथा अन्ते अह इति अस्ति, तद् डाट् द्वयं तद् त्यजामः. बालक अह इति अस्ति, बालक. तत्र आ इति अन्ते अस्ति, बालकः, अकारान्तः शब्दः. एवं सीता, तत्र आ इति अन्ते अस्ति, आकारान्तशब्दः. बालिका सीता पेटिका, एतत् सर्वमपि आ इति अन्ते अस्ति, आकार अन्तशब्दः. लेखनी इति अस्ति, लेखनी नदी जननी. ई ई ई इति अस्ति, ईकारान्तः शब्दाः, ईकारान्तः शब्दाः सन्ति. इदानीं नपुंसकलिङ्गे पुस्तकम् इति अस्ति, वाहनं पुस्तकम्. अत्र अम् इति अन्ते अस्ति. वस्तुतया तत्र लेखनसमये वयं जानीमः, लेखने एवं भवति. बालकः वयं दृष्टवन्तः,
तथा फलम इत्युक्ते फल अनन्तरं म इति अस्ति भवन्तः पश्यन्ति वा इति न जानामि सम्यक् न पश्यति अस्तु श्वः सम्यक् दर्शयामि अस्तु तथा अन्ते फलम् इति अस्ति अम् इति त्यजामः यथा डाट् द्वयं बालः इत्यत्र बालकः इत्यत्र पुरुषः तत्र अः इति विसर्गद्वयम् इत्युक्ते डाट् द्वयं विसर्गः तद् विना वयं पश्यामः तदा बालकः अकारान्तमस्ति एवं नपुंसकलिङ्गे अम् इति त्यजामः म इति त्यजामः आ इति तिष्ठति तदा तदपि नपुंसकलिङ्गशब्दः वाहनं पुस्तकम् एतत् सर्वमपि अकारान्तनपुंसकलिङ्गशब्दाः सन्ति एवं वयम् अद्य पर्यन्तं नामपदानां परिचयं प्राप्तवन्तः नामपदेषु अन्तलिङ्ग विभक्ति इति एकं कार्यं वयम् आरम्भं कृतवन्तः विस्तरणे इन् डीटेल् वि केन् लर्न् स्लोलि तथा अन्तसामान्यं परिचयः अस्माकम् अस्ति लिङ्गं विनो वचनम् आल्सो विनो अनन्तरं विभक्ति इन् डीटेल्ड् वयं नेक्स्ट् क्लास्तः वयं पठामः अस्तु एवं वयं नामपदानां परिचयं प्राप्तवन्तः इदानीम् अग्रिमं वयं पश्यामः विश्वजित् महोदय शेरिङ्ग् अत्र जम्बूफलानि पक्वानि पतन्ति विमले जले कपि कम्पितशाखायाः गुलुगुग्गुलु गुग्गुलु इति वयं श्लोकं पठितवन्तः तत्र वयं समाप्तम् इदानीम् अद्य द्वितीयं श्लोकं पठामः सर्वे पश्यन्ति किल अहं वदामि सर्वेपि अनुवदन्तु नाहं जानामि केयूरे नाहं जानामि केयूरे नाहं जानामि कुण्डले नाहं जानामि कुण्डले नूपुरे त्वभिजानामि नूपुरे त्वभिजानामि नित्यं पादाभिवन्दनात् नित्यं पादाभिवन्दनात् न अहं जानामि केयूरे एवं पदच्छेदः अस्ति न अहं जानामि केयूरे न अहं जानामि कुण्डले नूपुरे तु अभिजानामि नित्यं पादाभिवन्दनात् अत्र पश्यतु अहं वयं पठितवन्तः अहं जानामि अहं जानामि सः जानाति बालकः जानाति अहं जानामि एतस्य श्लोकस्य अर्थं भवन्तः स्वयं चिन्तयन्तु स्लोलि वि केन् थिङ्क् इन् संस्कृतं संस्कृतेन किञ्चित् किञ्चित् चिन्तनं करोतु यदा अहं जानामि तत्र न इति एकम् अस्ति तस्यार्थं न इत्युक्ते न इत्येव आङ्ग्लभाषायामपि नो नो इति अस्ति तदेव न इति अर्थः परिचितः अस्ति जानामि न जानामि ऐ डोण्ट् नो तावदेव अस्ति नास्ति वयं पठितवन्तः द्वितीयम् अस्ति केयूरे केयूरे इति शब्दः कः इदानीं पश्यतु वयं पठितवन्तः फलं फले फलानि
इदानीं पश्यतु फलं फले फलानि अत्रापि केयूरे इति अस्ति केयूरद्वयम् इति अर्थः अस्ति केयूरं केयूरम् इत्युक्ते कः अर्थः अत्र चित्रमस्ति अग्रे पश्यामः मन्दम् आगच्छति हा केयूरम् एतदस्ति केयूरं केयूरं हस्ते हस्ते धरति किल इन् हेण्ड्स् तत्र हेण्ड्स् मध्ये एवं बन्धनं करोति विशिष्य महिलाः राजा अपि महाराजा अपि करोति एवं केयूरं केयूरे पुनः किमस्ति नाहं जानामि केयूरे नाहं जानामि कुण्डले कुण्डलं कुण्डलं कुण्डले अत्रापि द्वयम् इति एव अर्थः कुण्डलं कुण्डले कुण्डलानि कुण्डलं कुण्डले कुण्डलानि कुण्डलद्वयम् नाहं जानामि केयूरे नाहं जानामि कुण्डले केयूरम् अपि न जानामि कुण्डलमपि न जानामि अनन्तरं किं जानाति नूपुरे नूपुरं नूपुरमस्ति पादे धरति विशिष्य बालिकाः महिलाः अपि पादे धरन्ति नूपुरं नूपुरं नूपुरे नूपुराणि श्रीकृष्णः अपि धरति वयं नूपुरधारी बालकृष्ण इत्यादि गीतानि जानीमः एवं नूपुरे इत्युक्ते नूपुरद्वयं नूपुरे तु अभिजानामि नूपुरं जानामि अभिजानामि जानामि इत्येव अर्थः नूपुरम् अभिजानामि नित्यं नित्यम् इत्युक्ते डैलि पादाभिवन्दनात् पादनमस्कारम् अभिवादनं पादनमस्कारं प्रतिदिनं करोति तेन कारणेन इति तद् शब्दम् अस्माकं कृते किञ्चित् नूतनम् अस्ति इन् डीटेल् वी केन् लर्न् लेटर् अस्तु तथा एतस्य सुभाषितस्य अर्थः एवमस्ति अहं केयूरं जानामि अथवा केयूरद्वयमपि जानामि कारणं क्षम्यतां कारणं किमस्ति केयूरम् एकं न भाग हस्तद्वये धरति अतः केयूरे इति केयूरे न जानामि कुण्डलं कुण्डलमपि कर्णं इयर् रिङ्ग्स् तत्र द्वये अपि धरति कर्णद्वयमस्ति टु इयर्स् अतः कुण्डले अपि न जानामि पुनः किं जानामि नूपुरद्वयमहं जानामि नूपुरे जानामि नित्यं नमस्कारकारणतः इति एषः श्लोकः रामायणस्य अस्ति रामायणं वयं जानीमः भारतस्य प्रथम इतिहासः अस्ति इतिहासे एवमस्ति रामस्य कथा अस्ति रामस्य अयनं रामायणम् इति अस्ति रामायणे एवं कथा यदा वयं तु जानीमः श्रीरामस्य राज्यं नष्टमभवत् अथवा मातुः वरस्य कारणेन रामः लक्ष्मणः सीता अपि वनं गच्छति वनगमनानन्तरं किञ्चित् अनन्तरं रावणः सीतायाः अपहरणं करोति एतां कथां वयं जानीमः तदनन्तरं सीता तु इदानीं नष्टा सीता न दृश्यते सीतायाः दर्शनं नास्ति रामः लक्ष्मणः अपि अत्यन्तं दुःखितौ भवतः अनन्तरम् अग्रे अग्रे गच्छतः रामलक्ष्मणौ गच्छतः वने किञ्चित् गमनानन्तरं हनुमान् आगतवान् हनुमतः दर्शनं भवति अनन्तरं सुग्रीवस्य दर्शनं भवति तदा सुग्रीवेण सह यदा उपविशति तदा सुग्रीवः प्रदर्शयति पश्यतु एतानि आभरणानि सन्ति मालाः सुवर्णस्य आभरणानि यदा वयं तत्र उपविशाम स्म तस्मिन् समये उपरितः पतितम् एकभाण्डं तदा उद्घाटितवन्तः तत्र सुवर्णानि सन्ति एतद् भवान् पश्यतु एतद् सीतायाः अस्ति वा पश्यतु तदा रामः वदति रामस्य अत्यन्तं दुःखमस्ति रामः वदति लक्ष्मण भवान् एव पश्यतु इति लक्ष्मणः पश्यति सः वदति अस्तु अत्र आभरणानि सन्ति अत्र कुण्डलमस्ति अनन्तरं केयूरमस्ति तदहं न जानामि कस्य इति परन्तु नूपुरम् अहं जानामि
पादे यद् धरति तद् नूपुरस्य मम परिचयः अस्ति. कारणम् अहं प्रतिदिनं सीतामातुः पादनमस्कारं करोमि. तद् कारणतः अहं प्रतिदिनं पश्यामि. नमस्कारकरणसमये पादे या नूपुरं यद् अस्ति तस्य दर्शनमपि भवति, अतः तद् मम परिचितमस्ति इति वदति. अत्र एकः विशेषः अंशः अस्ति, भारतीयसंस्कृतिः. भारतीयसंस्कृतिः एवं वदति, मातृवत् परदारेषु इति अस्ति. अन्य सर्वाः अपि महिलाः मातरः एव सन्ति. मातृसमानम् एव सर्वासां महिलानां दर्शनम् आवश्यकम्. कारणं माता अस्माकं कृते देवी अस्ति. वेदः वदति मातृदेवो भव पितृदेवो भव इति अस्ति. प्रथममस्ति, प्रथम ईश्वरः कः? प्रथम ईश्वरः माता एव अस्ति, जननी एव अस्ति. अतः प्रथमं माता, भवान् चिन्तयतु, भवतः देवता माता अस्ति इति. जननी अस्ति प्रथम ईश्वरः. एवं जनन्याः नमस्कारं करोतु, प्रतिदिनं जनन्याः नमस्कारं करोतु इति. अत्र यदा वने गमनसमये रामः अस्ति, रामः लक्ष्मणस्य ज्येष्ठः अस्ति, भ्राता अस्ति, एल्डर् ब्रदर् अस्ति, तस्य पत्नी अस्ति सीता. अतः सीता अपि लक्ष्मणस्य निमित्तं, लक्ष्मणस्य कृते, लक्ष्मणस्य दृष्ट्या माता एव अस्ति. अतः प्रतिदिनं लक्ष्मणः सीतादेव्याः पादनमस्कारं करोति स्म. पश्यतु कथम् अस्माकं संस्कृतिः अस्ति, इतिहासे कथं संस्कृतेः वर्णनमस्ति, परिचयः अस्ति. एतत् कारणं वयं सर्वेपि रामायणपठनम् अपि कुर्मः इति वदति. अस्तु, अत्र श्लोके वयं दृष्टवन्तः जानामि इति. नु आरम्भे अस्ति नाहं जानामि केयूरे, नाहं जानामि कुण्डले, नूपुरे त्वभिजानामि नित्यं पादाभिवन्दनात्. अत्र सर्वत्रापि अहं जानामि, अहं जानामि, अहं न जानामि, अहं न जानामि. एतद् पदद्वयम् अस्ति, जानामि इति अस्ति, न जानामि इति अपि अस्ति. अत्र न इत्युक्ते नेगेटिव् अर्थः भवति. पठति न पठति, लिखति न लिखति, विपरीतार्थः. संस्कृतं पठति, प्रतिदिनं संस्कृतं पठति, न पठति, अर्थद्वयमपि अस्ति. तथा मास्तु, प्रतिदिनं संस्कृतं पठतु. अतः प्रतिदिनं पठति न पठति, लिखति न लिखति, गायति न गायति. अहं भवति तर्हि किं भवति? अहं गायामि, अहं पठामि, अहं लिखामि. एवम् अहं मी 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 इति भवति. पठामि, लिखामि, गायामि, गच्छामि, उपविशामि, वदामि. बालकः वदति, बालकः गच्छति, बालकः उपविशति, बालकः गायति. अहं गायामि, अहं लिखामि. अत्र एकं चार्ट् अस्ति, अत्र पश्यतु. एकवचनं, द्विवचनं, बहुवचनं. वयं जानीमः, अस्माकं परिचितः शब्दः. एकवचनं, द्विवचनं, बहुवचनम् इति शब्दाः परिचिताः. तत्र छात्रः, छात्रौ, छात्राः परिचितशब्दः अस्ति. बालिका, बालिके, बालिकाः. जननी, जनन्यौ, जनन्यः. मित्रं, मित्रे, मित्राणि. अत्र एकः अंशः अस्ति, तदपि वदामि.
तत्र पश्यतु फलं फले फलानि वयं जानीमः, पुस्तकं पुस्तके पुस्तकानि, वाहनं वाहने वाहनानि, कुसुमं कुसुमे कुसुमानि, एतद् वयम् अस्माकं परिचितशब्दाः। अत्र अस्ति मित्रं मित्रे मित्राणि, मित्रं मित्रे समानमस्ति फलं फले, परन्तु अन्ते फलानि इति अस्ति, अत्र मित्राणि इति अस्ति। अत्र यथा शब्दानां मध्ये किञ्चित् परिभेदः भवति, स्माल् डिफरेन्स्। अत्र पश्यतु मित्रं, यदि वयं मित्रम् इति शब्दं स्प्लिट् कुर्मः, मा म इ मि त र अ त्र, एवं त्र इत्युक्ते ऋ रकारः तत्र अस्ति, अनन्तरम् अम् इति अस्ति, एतद् मित्रं। तदा स्वयमेकवारं ट्रै करोतु, यदि श्वः टुमारो अहं पुनः चित्रमपि प्रदर्शयामि, परन्तु टुडे यू हेव् टु डू सम् होम्वर्क्। भवन्तः जानन्ति इदानीं ज ज आ न आ न इ जननी, वयं जानीमः प्रथमपाठस्य नोट्स् मध्ये अपि तद् अस्ति, वयं स्मरामः, तदपि एकवारं पश्यतु, वयम् अधिकम् अभ्यासं कुर्मः। अथवा तथा मित्रम् इति शब्दमस्ति, तत्र तस्यापि स्प्लिटिङ्ग् करोतु, तथा र इति रकारः अस्ति तत्र, या रा ला वा इव रा इति, यत्र रा इति भवति, अथवा षा य षा षा सा ह षा षा सा ह, यदा पूर्वं वयम् अक्षरं यदा पठामः, अक्षरे अस्ति वर्णमाला अल्फबेट्स्, तत्र या रा ला वा षा षा सा ह एवं शब् वर्णाः सन्ति, तत्र रा अथवा षा, एतत् वर्णद्वयम् अनन्तरं न नकारः ता था दा ध न न भवति, तदा दट् न बिकम्स् न टा ठा डा ढ न भवति। अत्र तथैव मित्राणि फलानि आवश्यकमासीत्, बट् ड्यू टु दि रा सिलेबल् दट् न बिकम्स् बिकेम् न न, अतः मित्राणि इति भवति। अस्तु, इन् डीटेल् वी केन् लर्न् लेटर्, इदानीं जस्ट् टु अण्डर्स्टाण्ड् थिङ्ग्स्, एतत् पर्याप्तम्। अतः मित्रं मित्रे मित्राणि, नेत्रं किं भवति, नेत्रं नेत्रे नेत्राणि, चित्रं चित्रं चित्रे चित्राणि, पत्रं पत्रं पत्रे पत्राणि, चित्रं चित्रे चित्राणि, पत्रं पत्रे पत्राणि, मित्रं मित्रे मित्राणि, एतत् किञ्चित् पठन्तु पर्याप्तं। मित्रं मित्रे मित्राणि, चित्रं चित्रे चित्राणि, पत्रं पत्रे पत्राणि, एवं वयं वदामः, अस्माकं रूपपरिचयः भवति। यदा लोके इन् द वर्ल्ड् यदा वयं व्यवहारं कुर्मः, यदा जनैः सह वयं मिङ्गल् कुर्मः, वि हेव् टु अण्डर्स्टाण्ड् डिफ्रेण्ट् पीपल्, वि हेव् टु बिहेव् वित् डिफ्रेण्ट् पीपल्, तदर्थं किम् आवश्यकम्, तेषां परिचयः आवश्यकः। अपरिचितजनानां समीपं वयं सम्भाषणं न कुर्मः, टु अण्डर्स्टाण्ड् पीपल् वि हेव् टु नो देयर् नेम्, देयर् स्टेटस्, देयर् एजुकेशन् एण्ड् एव्रिथिङ्ग् अबौट् दम्, तदा वयम् अधिकम् अधिकं फेमिलियर् भवामः। In the same way, to use the words, to learn the language, we have to know about the words, sounds, shabdanam parichayah avashyakah. Ataha, atra shabdanam parichayah asti, namapadanam madhye, anta linka vachanam. Evam, in the same way, in the case of kriyapada, verbs, the same way,
देर आर आल्सो एकवचनम द्विवचनम बहुवचनम इज देर लिखति लिखतः लिखन्ति वयम् दृष्टवन्तः पठति पठतः पठन्ति बालकः पठति बालकौ पठतः बालकाः पठन्ति बालिका पठति बालिके पठतः बालिकाः पठन्ति मित्रं पठति मित्रे पठतः मित्राणि पठन्ति तत्र समानमस्ति बट् वेन् त्वं वयं पूर्वं पठितवन्तः नत्वहं कामये राज्यम् इति सुभाषिते तथैव का त्वं बाले इति सुभाषिते त्वम् इति शब्दः अस्ति का त्वं बाले काञ्चनमाला तस् पाठे त्वम् इति शब्दं वयं पठितवन्तः अर्थः तु भवान् इव अस्ति केचन प्रश्नं कृतवन्तः वाट् इस् दि डिफरेन्स् बिट्वीन् त्वम् एण्ड् भवान् एक्चुलि देर् इस् नो डिफरेन्स् इन् द मीनिङ्ग् बट् इन् द यूसेज् सम् डिफरेन्स् इस् देर् लघु भेदः अस्ति तत्र सः भेदः इस् डिनोटिङ्ग् हियर् अत्र अस्ति वयं पश्यामः यदि छात्रः लिखति भवान् लिखति भवती लिखति हियर् भवान् एण्ड् भवति द मीनिङ्ग् इस् सेम् आफ् त्वं परन्तु भवान् पुरुषं सूचयति भवती स्त्रीरूपं सूचयति दट् इस् द डिफरेन्स् परन्तु तद् एक कैण्ड् आफ् वर्ड्स् मध्ये अन्तर्भवन्ति एक ग्रूप् मध्ये अन्तर्भवति ते सर्वे प्रथमपुरुषः इति वयं वदामः यदा प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः शब्दत्रयमस्ति इन् द फस्ट् लैन् वि केन् सी प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः आङ्ग्लभाषायां वयं जानीमः किञ्चित् भिन्नम् अस्ति इट् इस् उल्टा अस्ति तत्र फस्ट् पर्सन् सेकेण्ड् पर्सन् एण्ड् थर्ड् पर्सन् हु इस् दि फस्ट् पर्सन् ऐ एण्ड् सेकेण्ड् पर्सन् यु तत् समानमस्ति थर्ड् पर्सन् हि बट् इन् द केस् आफ् संस्कृत् संस्कृतम् इत्युक्ते कल्चर्ड् संस्कृतियुक्ता भाषा भारतीयसंस्कृतेः तत्र प्रतिफलनमस्ति वि केन् सी इण्डियन् कल्चर् भारतीयकल्चर् एक्चुलि इट् इस् नाट् इण्डियन् कल्चर् भारतीयकल्चर् सनातनधर्मः वि केन् सी इन् द लेङ्ग्वेज् इट् सेल्फ् एतद् क्रमं तद् सूचयति हियर् प्रथमपुरुषः फस्ट् पर्सन् एक्चुलि किम् अस्ति सः हि इति अस्ति हि इत्युक्ते इङ्ग्लिश् भाषायां थर्ड् पर्सन् अस्ति परन्तु भारतीयभाषायां विशिष्य संस्कृतभाषा मध्ये फस्ट् पर्सन् हि अस्ति सः सः बालकः छात्रः बालिका जननी एवम् अन्यः अस्ति एषा संस्कृतिः किं वदति अतिथि देवो भव गेस्ट् इस् युवर् गाड् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव दिस् इस् दि कल्चर् अतः संस्कृतभाषा इट्सेल्फ् अस्माकं धर्मम् अस्माकं संस्कृतिं प्रदर्शयति पाठयति अस्तु अतः प्रथमपुरुषः इत्युक्ते अतिथिः अस्ति हि अस्ति मध्यमपुरुषः सेकेण्ड् पर्सन् तत् सेम् अस्ति यु त्वं यदा मध्यमपुरुषः भवति त्वम् इति शब्दस्य उपयोगः भवति देन् लिखति चेञ्ज् भवति लिख सि भवति त्वं सि तत् चेञ्ज् नूतनम् अस्ति अस्माकं कृते फोर् अस् दट् इस् न्यू वयं गतसुभाषिते पठनं कृतवन्तः हियर् वि केन् गेट् दि सङ्ग्रहः आफ् दट् थिङ्ग्स् तृतीयमस्ति उत्तमपुरुषः उत्तमपुरुषः इत्युक्ते आङ्ग्लभाषायां फस्ट् पर्सन् अस्ति अत्र वयं थर्ड् पर्सन् इति वदामः परन्तु थर्ड् पर्सन् यदि
अहम तथा बिहेव करोमि अतिथि कृते फर्स्ट चॉइस सेकंड चॉइस फॉर यू देन आई बिकम्स उत्तम पुरुष एवं रीति अस्ति तदा एक्चुअली अहम थर्ड पर्सन अस्मि थर्ड पर्सन उत्तम पुरुषः भवति यदि अहम एवं बिहेव करोमि तर्हि देन ओनली अतः थ्रू लर्निंग संस्कृतम वी कैन अक्वायर मोर एंड मोर नॉलेज अबाउट अवर कल्चर अनंतरम उत्तम भारतीयः वयम् भवामः भवतु अत्र यदा अहम् इति भवति उत्तमपुरुषः तदा सी अगेन चेंजेस टू मी टी मी तद् वयं पूर्वं पठितवन्तः संभाषणवर्गे बालकः पठति बालिका पठति मित्रं पठति अहम् पठामि अहम् लिखामि अहम् गच्छामि वयं जानीमः अस्तु इदानीं किञ्चित् एकम् अभ्यासं कुर्मः अहं पृच्छामि दीपा भगिनी एकं वाक्यं दीपा भगिनी एवम् एतद् वाक्यं पठति वा पठति इति अस्ति अत्र छात्रः यूयं महिला अहं वयम् आवाम् एतत् सर्वम् अस्ति एकवारं पठति वा छात्रः पठति पठति अहं पठामि उत्तमम् यूयं पठत उत्तमम् वयं पठामः उत्तमम् महिला पठति आवां पठावः आवां पठावः उत्तमम् धन्यवादः धन्यवादः गायत्री कुलकर्णी भगिनी गायत्री कुलकर्णी गच्छति बाला गच्छति युवां गच्छत वयं गच्छामः त्वं गच्छसि जननी गच्छति शिक्षिके गच्छावः न शिक्षिके गच्छतः पठति पठतः अस्तु धन्यवादः एकवारं वयं पठामः नेक्स्ट् स्लैड् एकवारं पश्यामः तत्र पठति पठतः पठन्ति लिखति लिखतः लिखन्ति लिखसि लिखतः अत्र न आगतमस्ति चिन्ता मास्तु लिखति लिखतः उत्तमम् अत्र अस्ति पश्यतु प्रथमपुरुषः एकवचनं लिखति लिखतः लिखन्ति लिखसि लिखतः लिखत लिखामि लिखावः लिखामः एकवारं पठति वा अहं वदामि सर्वे अनुवदन्तु लिखति लिखतः लिखन्ति लिखति लिखतः लिखन्ति लिखसि लिखतः लिखत लिखसि लिखतः लिखत लिखामि लिखावः लिखामः लिखामि लिखावः लिखामः एतत् एवं किञ्चित् वारं वारम् अगेन् एण्ड् अगेन् इति वयं पठामः लिखति लिखतः लिखन्ति लिखसि लिखतः लिखत लिखामि लिखावः लिखामः पुनः लिखति लिखतः लिखन्ति लिखसि लिखतः लिखत लिखामि लिखावः लिखामः लिखति लिखतः लिखन्ति लिखसि लिखतः लिखत लिखामि लिखावः लिखामः समानं पठति पठति पठतः पठन्ति पठसि पठतः पठत पठामि पठावः पठामः
वसति वसति वसतः वसन्ति वससि वसतः वसथ वसामि वसावः वसामः तिष्ठति तिष्ठति तिष्ठतः तिष्ठन्ति तिष्ठसि तिष्ठतः तिष्ठथ तिष्ठामि तिष्ठावः तिष्ठामः इदानीं माधुरी भगिनी एकवारम् एवं नवरूपाणि वदति वा अत्र पश्यतु अनन्तरं वदतु आं महोदय लिखति लिखति वदति वा नवरूपाणि नैन् फार्म्स् वदतु लिखति लिखतः लिखन्ति लिखसि लिखतः लिखथ लिखामि लिखावः लिखामः उत्तमम् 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 इदानीं मनस्विनी मनस्विनी भगिनी वदति वा पश्यति पश्यति पश्यतः पश्यन्ति पश्यसि पश्यथ पश्यथ पश्यामि पश्यावः पश्यामः उत्तमम् उत्तमं धन्यवादः ममता भगिनी वदति वा पृच्छति पृच्छति ममता भगिनी नवरङ्गमहोदय वदति वा आं महोदय पृच्छति पृच्छति पृच्छतः पृच्छन्ति पृच्छसि पृच्छथः पृच्छथ पृच्छामि पृच्छावः पृच्छामः उत्तमम् उत्तमम् फणिश्री भगिनी वदति वा नमो नमः महोदय नृत्यति नृच्यति नृच्यतः नृत्यन्ति नृच्यसि नृच्यथः नृच्यथ नृत्यामि नृत्यावः नृत्यामः उत्तमम् उत्तमं धन्यवादः अस्तु धन्यवादः एवं वयम् एतेषां सर्वक्रियापदानां अहं चिन्तयामि एव्रिबडि गोट् दि क्रियापदकोष्टकम् देर् वर् मेनी थिङ्ग्स् ऐ थिङ्क् मोर् देन् फोर् फैव् पेजस् प्रथममस्ति गीतम् अनन्तरं सङ्ख्या अस्ति अनन्तरं क्रियापदानि सन्ति भिन्नभिन्नक्रियापदानि तस्य अर्थः अस्ति इन् द सम्भाषणवर्ग वि प्राक्टीस्ड् दट् पेपर् आल्सो तद् पश्यतु तत्र भिन्नभिन्नक्रियापदानि सन्ति तद् स्वीकरोतु अनन्तरम् एवं लिखति लिखतः लिखन्ति इव एकैकस्य क्रियापदस्य रूपाणि स्वयम् एकवारं परिशीलयन्तु जस्ट् एकवारं प्राक्टीस् करोतु सेम् रीति अस्ति नो डिफरेन्स् चलति चलतः चलन्ति धावति धावतः धावन्ति धावसि धावतः धावथ धावामि धावावः धावामः घातति घाततः घादन्ति घादसि घाततः घातथ घादामि घादावः घादामः एवं प्रकारेण भिन्नभिन्नक्रियापदस्य उपयोगं कुर्वन्तु अस्तु अत्र एतावत्पर्यन्तं वयम् अंशद्वयं पठितवन्तः नेक्स्ट् स्लैड् वयं पश्यामः तत्र नामपदं नामपदस्य रूपत्रयं बालकः बालकौ बालकाः नदी नद्यौ नद्यः बालिका बालिके बालिकाः वृक्षं वृक्षे वृक्षः वृक्षौ वृक्षाः फलं फले फलानि क्रियापदे अस्ति लिखति लिखतः लिखन्ति लिखत लिखसि लिखतः लिखथ लिखामि लिखावः लिखामः तत्र अहम् आवां वयं त्वं युवां यूयम् एतत् अस्ति एतदेव वयं गतसुभाषितानां द्वारा पठितवन्तः इदानीं वयं द्वितीयं सुभाषितं पश्यामः अत्र समानम् एव अस्ति उत्साहो बलवान् आर्य नास्त्युत्साहात् परं बलम्
सोत्साहस्य च लोकेषु न किञ्चितपि दुर्लभम्। अहं वदामि, एकवारं सर्वे वदन्तु। उत्साहो बलवान् आर्य, उत्साहो बलवान् आर्य, नास्त्युत्साहात् परं बलम्, नास्त्युत्साहात् परं बलम्। सोत्साहस्य च लोकेषु, सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभम्, न किञ्चिदपि दुर्लभम्। उत्साहो बलवान् आर्य, नास्त्युत्साहात् परं बलम्। सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभम्। कः पठति एकवारं? मनस्विनी भगिनी एकवारं पठति वा? एकवारं सुभाषितं पठति वा? नास्त्युत्साहात् परं बलम्, सोत्साहस्य च लोके न किञ्चिदपि। उत्तमं। नवल किशोर महोदय एकवारं वदति वा? नवल किशोर जी। साहो बलवानर्य, नास्ति साहत् परं बलम्, सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभम्। उत्तमं, धन्यवादः, धन्यवादः। एषः श्लोकः अपि वाल्मीकिरामायणस्य अस्ति। अहं चिन्तयामि भवतां परिचयः अस्ति अस्य श्लोकस्य। भारतस्य प्रधानमन्त्रिमहोदयः नरेन्द्रमोदीमहोदय यदा लाक्डौन् आरम्भः आसीत् तद्दिने, लाक्डौन् आरम्भदिने तस्य भाषणे एतस्य श्लोकस्य उच्चारणं कृतवान्। तदा सर्वत्र उत्साहः आवश्यकः। उत्साहः एव सर्वस्यापि बलम्, शक्तिः। उत्साहात् परं बलं नास्ति। उत्साहेन विना अन्य शक्तिः नास्ति। उत्साहः बलवान् आर्य, नास्ति उत्साहात् परं बलम्, सोत्साहस्य च लोकेषु न किञ्चित् अपि दुर्लभम्। एवं पदानि सन्ति। उत्साहः, उत्साहः, इदानीम् एकवारं पश्यतु, बालः, बालकः, हस्तः, ग्रामः इति अस्ति। उत्साहः, उत्साहः, उत्साहौ, उत्साहाः। बलं, बलं समानशब्दः अस्ति। किं? फलं, फलं, बलं, जलं समानमस्ति। बलं, बले, बलानि। दुर्लभं, दुर्लभे, दुर्लभानि। एते शब्दाः परिचितशब्दाः। अत्र सुभाषितस्य अर्थः एवमस्ति, उत्साहः अत्यन्तं शक्तिमान् अस्ति, उत्साहस्य अपेक्षया अन्य शक्तिः नास्ति। सम्यक् उत्साहः सर्वदापि अत्यन्तम् उत्साहः आवश्यकः। उत्साहः इत्युक्ते वयं तु जानीमः, उत्साहः तु उत्साहः एव। तथा enthusiastically we have to live every moment. Tatha enthusiasm avashyakam to do anything and everything I can do. Tatha atmavishwasena nirantaram prayatnah avashyakam. Efforts, continuous efforts with enthusiasm. Tatha utsahena vayam prayatnam kurumaha
शक्ति जीवन आधार बेस ऑफ लाइफ द एनर्जी ऑफ लाइफ इज दैट ओनली उत्साह अस्ति अतः उत्साह परम अन्यत् नास्ति अग्रिमं किं वदति सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभं यः निरन्तरं उत्साहेन जीवति हू लिव्स विथ सो पावरफुल एन्थुसियासम एनर्जी तस्य लोके दुर्लभं किमपि नास्ति असाध्यं देयर इज नथिंग इम्पॉसिबल फॉर हिम एवरीथिंग कैन अटेन थ्रू हिज कंटिन्यूअस enthusiastic effort. Vayam janimaha Abraham Lincoln. Abraham Lincoln kaha asit. Abraham Lincoln anantara kale American president loka vishrutaha. Parantu tasya janma samaye sahaika samanya janaha. Eka grame in a remote village eka takshakasya putra rupena. Takshakaha itipte the carpenter. तस्य पुत्ररूपेण सः जन्म प्राप्तवान् अत्यन्तं दारिद्र्यम् आरोग्यक्लेशः पठनं कष्टेन पठनं कृतवान् एवमेवमेव परन्तु कण्टि निरन्तरं तस्य परिश्रमः आसीत् परिश्रमेण सः अग्रे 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 गतवान् अनन्तरं सः चिन्तितवान् अमेरिका जनसमाजे समाजे डिफ्रेन्सियेशन् अस्ति कास्ट् डिफरेन्स् भिन्नभिन्नभेदभावः भेदभावस्य निवारणं करणीयम् अमेरिकन् पीपल् सर्वेपि समानाः आवश्यकाः ह्युमेनिटि तत्र अधिकम् आवश्यकं सः चिन्तितवान् सर्वे समानाः मनुष्यत्वं तत् तत्र अधिकम् आवश्यकं ब्लैक् वैट् दिस् एण्ड् देट् दट् डिफरेन्स् सर्वमपि गच्छतु तथैव समाजस्य उन्नतिः भवति तथा सः निरन्तरं प्रयत्नम् आरब्धवान् तदर्थं हि कण्टेस्टेड् इलेक्शन् मध्ये स्थितवान् पराजयः अगेन् कण्टेस्टेड् पराजयः पुनः कण्टेस्ट् पराजयः अन्ते सः चिन्तितवान् अय्यो मम जीवनं समाप्तम् ऐ एम् कमिट् सुसैड् इति चिन्तितवान् आत्महत्यां कर्तुं निश्चितवान् परन्तु चिन्तितवान् किं करोमि पुनः अगेन् सः प्रयत्नं कृतवान् अनन्तरं सः विजयं प्राप्तवान् अमेरिकन् प्रेसिडेण्ट् अभवत् नियमम् आनीतवान् भेद विचाराणां समाजस्य डिफरेन्सस् सर्वं परिहर्तुं चेञ्ज् कर्तुं सः अत्यन्तं प्रयत्नं कृतवान् सफलः अभवत् हि सक्सीडेड् इन् हिस् लैफ् तत् ट्रमेण्डस् चेञ्जस् समाजे आगतम् अमेरिका लोकस्य मेप् मध्ये उपरि आगतं परन्तु तस्य पृष्ठतः अब्राहम् लिङ्कन् इति एकः सामान्यमनुष्यः सः किमिति सूपर्मेन् न आसीत् कामन् मेन् परन्तु निरन्तरपरिश्रमस्य कारणेन उत्साहस्य कारणेन उत्साहपूर्णपरिश्रमस्य कारणेन सः लोके प्रसिद्धः अभवत् केवलं प्रसिद्धिः न केवलं फेम् न किमपि ट्रमेण्डस् चेञ्ज् आनीतवान् पासिटिव् चेञ्ज् आनीतवान् इन् द सोसैटि मित्राणि एतदेव प्रधानमन्त्री अपि उक्तवान् जीवने रामः अपि रामलक्ष्मणयोः संवादः एव अस्ति अत्र रामायणे जीवने तत्र दुःखेन किं करोमि इति चिन्तयित्वा न उपवेशनं करणीयं सर्वदा आनन्देन प्रयत्नं करोतु यु केन् अटैन् एनीथिङ्ग् एण्ड् एव्रिथिङ्ग् सर्वं प्राप्तुं शक्नोति तत्र सीमा नास्ति किं प्राप्नोति इत्यस्य एवं सुभाषितं वदति उत्साहो बलवान् आर्य नास्त्युत्साहात् परं बलम् सोत्साहस्य च लोकेषु न किञ्चिदपि दुर्लभम् अतः वयम् अत्र सुभाषिते किं किम् अस्ति इति एकवारं पश्यामः अत्र नास्ति अस्ति नास्ति इति शब्दः अस्ति अस्ति वयं तु जानीमः पुस्तकम् अस्ति लेखनी नास्ति कूपी अस्ति जलं नास्ति मस्तकम् अस्ति बुद्धि
ಎದ್ ಚಿಂತೆಯದು ಯು ಕ್ಯಾನ್ ಥಿಂಕ್ ವಾಟ್ ಈಸ್ ದೇರ್ ಬುದ್ಧಿ ಅಸ್ತಿ ನಾಸ್ತಿ ಏವಂ ಅಸ್ತಿ ನಾಸ್ತಿ ಇತಿ ಶಬ್ದಃ ಅಸ್ತಿ ಅತ್ರ ಅಸ್ತಿ ಇತಿ ಶಬ್ದಸ್ಯ ರೂಪಾಣಿ ಪಶ್ಯಾಮಃ ಯಥಾ ವಯಂ ಪಠಿತವಂತಃ ಪಠತಿ ಪಠತಃ ಪಠಂತಿ ಪಠಸಿ ಪಠತಃ ಪಠತ ಪಠಾಮಿ ಪಠಾವಃ ಪಠಾಮಃ ಹಿಯರ್ ವಿ ಕ್ಯಾನ್ ಸಿ ಎ ನ್ಯೂ ವರ್ಡ್ ಅಸ್ತಿ ಇತಿ ತದಾ ಅಸ್ತಿ ಇತಿ ಭವತಿ ಸ್ವಲ್ಪಂ ತಸ್ಯ ಚೇಂಜ್ ಅಸ್ತಿ ಇನ್ ದ ಫಾರ್ಮ್ಸ್ ಅಸ್ತಿ ಸ್ಥಃ ಸಂತಿ ಅಸಿ ಸ್ಥಃ ಸ್ಥ ಅಸ್ಮಿ ಸ್ವಃ ಸ್ಮಃ ಏಕವಾರಂ ಪಠಾಮಃ ಅಸ್ತಿ ಸ್ಥಃ ಸಂತಿ ಅಸ್ತಿ ಸ್ಥಃ ಸಂತಿ ಅಸಿ ಸ್ಥಃ ಸ್ಥ ಅಸಿ ಸ್ಥಃ ಸ್ಥ ಅಸ್ಮಿ ಸ್ವಃ ಸ್ಮಃ ಅಸ್ಮಿ ಸ್ವಃ ಸ್ಮಃ ಏತಸ್ಯ ವಾಕ್ಯಂ ಏಕವಾರಂ ಪಶ್ಯತು ವೃಕ್ಷಃ ಅಸ್ತಿ ವೃಕ್ಷೌ ಸ್ಥಃ ವೃಕ್ಷಾಃ ಸಂತಿ ಇದಾನಿಂ ವೃಕ್ಷಃ ಇತಿ ಸ್ಥಾನಂ ಪರಿವರ್ತಯತು ಅನ್ಯ ಶಬ್ದಂ ಸ್ವೀಕರೋತು ಪುಸ್ತಕಂ ಅಸ್ತಿ ಪುಸ್ತಕೇ ಸ್ಥಃ ಪುಸ್ತಕಾನಿ ಸಂತಿ ಬಾಲಿಕಾ ಅಸ್ತಿ ಬಾಲಿಕೇ ಸ್ಥಃ ಬಾಲಿಕಾಃ ಸಂತಿ ಜನನೀ ಅಸ್ತಿ ಜನನ್ಯೌ ಸ್ಥಃ ಜನನ್ಯಃ ಸಂತಿ ಏವಂ ಅಸ್ತಿ ಸ್ಥಃ ಸಂತಿ ತ್ವಂ ಭವತಿ ಪರಿವರ್ತನಂ ಸೀ ಯದಾ ಸರ್ವದಾಪಿ ತ್ವಂ ಭವತಿ ವಿ ಹ್ಯಾವ್ ಟು ಸೀ ಸೀ ಆಗಚ್ಚತಿ ತ್ವಂ ಸೀ ತ್ವಂ ಅಸಿ ಯುವಾಂ ಸ್ಥಃ ಯೂಯಂ ಸ್ಥ ಏಕಂ ವಾಕ್ಯಂ ಅಸ್ಮಾಕಂ ಪರಿಚಿತಂ ಭವತಿ ವಯಂ ಪರಿಚಿತಾಃ ಏಕಸ್ಯ ಶಬ್ದಸ್ಯ ಏಕಸ್ಯ ವಾಕ್ಯಸ್ಯ ತತ್ವಮಸಿ ತತ್ ತ್ವಂ ಅಸಿ ದ್ವಯಮಪಿ ವಯಂ ಜಾನೀಮಃ ತತ್ ತ್ವಂ ಅಸಿ ದಟ್ ತ್ವಂ ಅಸಿ ಏವಂ ತತ್ ತ್ವಂ ಅಸಿ ಯುವಾಂ ಸ್ಥಃ ಯೂಯಂ ಸ್ಥ ಅಹಂ ಬ್ರಹ್ಮಾಸ್ಮಿ ಅಹಂ ಅಸ್ಮಿ ಆವಾಂ ಸ್ವಃ ವಯಂ ಸ್ಮಃ ಏವಂ ಅಸ್ತಿ ಸ್ಥಃ ಸಂತಿ ಏಕವಾರಂ ಫಣಿಶ್ರೀ ಭಗಿನಿ ಏಕವಾರಂ ವದತಿ ವಾ ಅಸ್ತಿ ಸ್ಥಃ ಸಂತಿ ಅಸ್ತಿ ಸ್ಥಃ ಪೂರ್ಣಂ ಏಕವಾರಂ ಪಠ ಬಾಲಕಃ ಅಸ್ತಿ ಬಾಲಕೌ ಸ್ಥಃ ಬಾಲಕಾಃ ಸಂತಿ ತ್ವಂ ಅಸಿ ತ್ವಂ ಅಸಿ ಯುವಾಂ ಸ್ಥಃ ಯೂಯಂ ಸ್ಥ ಅಹಂ ಅಸ್ಮಿ ವಾಂ ಸ್ವಃ ವಯಂ ಸ್ಮಃ ಉತ್ತಮಂ ಉತ್ತಮಂ ಸುರೇಶ್ ಮಹೋದಯ ಅಸ್ತಿ ವಾ ಸುರೇಶ್ ಮಹೋದಯ ಅಸ್ತಿ ನಮಸ್ತೆ ಮಹೋದಯ ಏಕವಾರಂ ವದತಿ ವಾ ವಾಹನಂ ಅಸ್ತಿ ವಾಹನೇ ಸ್ಥಃ ವಾಹನಾನಿ ಸಂತಿ ಉತ್ತಮಂ ತ್ವಂ ಅಸಿ ಯುವಾಂ ಸ್ಥಃ ಯೂಯಂ ಸ್ಥ ಅಹಂ ಅಸ್ಮಿ ಆವಾಂ ಸ್ವಃ ವಯಂ ಸ್ಮಃ ಉತ್ತಮಂ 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 ಅಗ್ರೆ ಗಚ್ಚಾಮಃ ಏವಂ ಅಸ್ತಿ ಸ್ಥಃ ಸಂತಿ ಅಸಿ ಸ್ಥಃ ಸ್ಥ ಅಸ್ಮಿ ಸ್ವಃ ಸ್ಮಃ ಏತದಪಿ ಏಕವಾರಂ ಪಠಾಮಃ ಸ್ಮರಣೆ ಸ್ಥಾಪಯಾಮಃ ಇದಾನಿಂ ಅತ್ರ ಕೇಚನ ಶಬ್ದಾಃ ಸಂತಿ ಅತ್ರ ವಾಕ್ಯಂ ವದತು ಮನುಷ್ಯಃ ಅಸ್ತಿ ಅಹಂ ಅಸ್ಮಿ ಕೇಶಾಃ ಸಂತಿ ಅಹಂ ಭಾರತೀಯಃ ಅಸ್ಮಿ ವಯಂ ಭಾರತೀಯಾಃ ಸ್ಮಃ ಏವಂ ಕ್ರಮೇಣ ಅನ್ಯೇಪಿ ವದಂತು ಮನುಷ್ಯಃ ಅಸ್ತಿ ಅಹಂ ಅಸ್ಮಿ ಕೇಶಾಃ ಸಂತಿ ಅಹಂ ಭಾರತೀಯಃ ಅಸ್ಮಿ ವಯಂ ಭಾರತೀಯಾಃ ಸ್ಮಃ ಇದಾನಿಂ ಮಾಧುರಿ ಭಗಿನಿ ಅಸ್ತಿ ಏಕವಾರಂ ವದತಿ ವಾ ಸೆಕೆಂಡ್ ಲೈನ್ ಬಾಲಿಕಾ ಅಸ್ತಿ ತ್ವಂ ಅಸಿ ಆವಾಂ ಸ್ಮಃ ಸ್ಥಃ ಸ್ವಃ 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 ಬಾಲಕಾಃ ಉತ್ತಮಾ ಸಂತಿ ಅಹಂ ಸಜ್ಜನಃ ಅಸ್ಮಿ
उत्तमम् उत्तमम् इदानीं वर्षिणी भगिनी वदति वा जनाः जनाः सन्ति लेखकः अस्ति अहं गायकः अस्मि बालिका सुन्दरी अस्ति पुष्पं सुन्दरम् अस्ति उत्तमम् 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 सोहं महोदय वदति वा सोहं महोदय नमो नमः फले स्त्वा स्त्वा नयने स्त्वा त्वं लेखक असि अस्तु स्था संस्कृतं सरलम् अस्ति उत्तमं संस्कृतं सरलम् अस्ति सम्यक् धन्यवादः एवं प्रकारेण वयम् एतस्य अधिकम् अभ्यासं कुर्मः एकवारं एतस्य अधिकम् अभ्यासं कुर्मः पर्याप्तं भवति अस्तु इदानीं सम्भाषणमेकं शृणुमः अत्र अद्य सम्भाषणं कर्तुं कः आगतवान् अस्ति अहं चिन्तयामि वर्षिणी भगिनी विशालमहोदयः अस्ति वा आं महोदय एकवारं सम्भाषणं करोति नमस्ते नमस्ते वदतु कुशलम् अस्मि गृहस्य अन्तः आगच्छतु उपविशतु भवती किम् सम्यक् अस्मि शुभं भवतु जन्मदिनं नूतनयुतकं सम्यक् अस्ति भवान् कुतः क्रीतवान् जन्मदिनं विस्मरति परन्तु भवती स्मरति एतत् युतकम् अहं जयपुरतः क्रीतवान् अस्तु अस्तु मधुरं बहु सम्यक् अस्ति भवान् सम्यक् पचति मम कृते उपहारम् आनयति वा भोः आनयामि एतत् स्वीकरोतु अहम् एतत् कथं विस्मृतवती उपहारे पुस्तकमस्ति अथवा तत् एव साधारणं पुस्तकं नास्ति भवान् एव उद्घाटित्वा पश्यतु एतत्तु आङ्ग्ल संस्कृत शब्दकोशः अस्ति भवती कथं जानासि तत् संस्कृतं पठितुम् इच्छामि अहम् अन्तर्यामि अस्मि एतत् जन्मदिनः दिनतः त्वम् अवश्यं संस्कृतं पठतु संस्कृतं भाषा न संस्कृतमेव संस्कृतिः अस्ति अहमपि संस्कृतं पठितुम् इच्छामि आम् अद्य श्वः अहं संस्कृतभारत्याः IITR संस्कृतक्लबस्य च संस्कृतकोशं करोमि भवान् अपि आगच्छतु अस्तु पुनर्मिलावः अस्तु धन्यवादः उत्तमम् उत्तमं धन्यवादः उत्तमम् उत्तमम् एवं प्रतिदिनं वयं भिन्नभिन्नसम्भाषणं कुर्मः अहं चिन्तयामि श्वः लोकेशमहोदयः तथा अर्षितमहोदयः करिष्यति इति अस्तु सज्जः अस्ति वा लोकेशमहोदय अस्तु चिन्तयतु अस्तु अद्य वयं समापयामः अद्य वयं
नामपदानां सङ्ग्रहं कृतवन्तः बालकः बालकौ बालकाः अन्तः लिङ्गवचनं पठितवन्तः स्मृतवन्तः लिखति लिखतः लिखन्ति लिखसि लिखतः लिखथ लिखामि लिखावः लिखामः तत्र पुरुषत्रयम् इति यद् पर्सन् विषये पठितवन्तः प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः इति अनन्तरम् अस्ति स्तः सन्ति असि स्थः स्थ अस् अस्मि स्वः स्मः एतेषां पठनं कृतवन्तः एकवारं स्मरामः पुनः श्वः मिलामः नमस्ते इदानीं शान्तिमन्त्रं वदामः विश्वजित् महोदय भवन्तु सुखिनः सर्वे भद्राणि पश्यन्तु मा कश्चिद् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः नमस्ते शुभरात्रि।